ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमप्यागतो रणम् उपगम्या प्रविद्राम मगस्त्यो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन्वत्स जयिष्यसे आदित्यहृदयम् पुण्यं सर्वशत्रो विनाशनम् जयावहं जपं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं प्रणाशनम् चिन्ताशोक प्रशमन रश्मिमन्तं समुद्यन्तं देवासुरनमस्तृतम् पूजयस्व विवस्वन्तं भास्करं भुवनीश्वरम् सर्वदेवात्मको रोष तेजस्वी रस्मि भावना एष देवा सुरगणान् लोकान् पापी गभीस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रोदनद कालो यमः सोमो आं पां पितरो वसवसाध्य अश्विनौ मरुतो मनुः वायुर्वहनी प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यः खगः पूसागवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः हरिदस्व सहस्रार्चिः सप्त सप्तचिमान् तिमिरुन्मथन शम्भो स्पष्टा मार्तण्डकोऽ हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्काशिशिरनाशन व्योमनाथस्तमो भेदीयजुः सामपारगः ो विन्ध्यवीथिप्लवङ्गमः आतपीमण्डली मृत्यु पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जया जय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमुग्नाय हिमग्नाय शत्रुघ्नायामितात्मनि कृतनग्नाय देवाय ज्योतिषाम्पतये नमः तप्तजामीकराभाय हरये विश्वकर्मणि नमस्तमोऽभिनिग्नाय रुचये लोकसाक्षिणे नासत्येष वैभूतं त्वमेव सृजति प्रभुः पायत्येष तपत्ये स वर्षत्ये स गवस्तिभिः एष सुप्तेषु सु जागर्तिम् भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभु एनमापत्सु कृच्छेषु कान्तारीषु भयेषु च कीर्तयन्पुरुष कश्चिन्नावसीदति राघव पूज्यस्वेनमेकाग्रो देवदेवं जगतपतिम् एतत् त्रिगुणितं युद्धे युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगामसा यथागतम् एतच्छुत्वा महातीजा भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्यपत्वेदं परं हर्षमवाप् सुचिरभूत्वा धनुराधाय वीर्यवान् रावणम् प्रेक्ष्य हृष्टात्मा जयार्थम् समुपागतम् सर्वयत्नेन महता व्रतस्तस्य वदेभवत् अथरविरवदनिरीक्ष्य रामम् मुदितमनाः परमम् प्रहिष्यमाणः निशि संशयम् विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यकवचम् श्रृणुस्वामुनिशार्दूल सूर्यस्य कवचम् शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदिप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रामेतदुदीरयेत् शिरोमे वास्करा पातु ललाटे मेमि तद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः धर्मगृणिं पातु वदनं वेदवाहनः जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दौ प्रभाकरम् पातु वक्षः पातो जनप्रियः पातु पादौ द्वादश आत्मा सर्वागम् सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददातीयः करे तस्य वसगाः सर्वसिद्धयः सुश्रातो यो जपे सम्यक् यो धीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति ॐ अरुणाय नमः ॐ शरण्याय नमः ॐ करुणारससिन्धवे नमः ॐ अस्मान् बलाय नमः ओमार्दरक्षकाय नमः ओम आदित्याय नमः आदिभूताय नमः ओम वेदिने नमः ओम ओम अखिलज्ञाय नमः ओम अनंताय नमः ओम ओं नमः ओम विज्ञा नमः ओम नमः ओम भानवी नमः ओम इंदिरा मंजिराताय नमः ओम वंदनीयाय नमः ओम ईशाय नमः ओं सुप्रसन्ना नमः ओम सुशीलाय ओम सुवर्चसे वसुप्रदाय नम ओं वसवे नम ओम वसुदेवाय नम होज्ज्वलाय नम उग्ररूा नम ऊर्धगाय नम ओम विवस्वते नम उद्यति किलाय नम ओम ऋषिकेशा नम ऊर्जस्वलाय नम ओं वीराय नम ओम निर्जराय नम ओं जयाय नम ओम उया भावयुक्तसारथाय नम ഋഷി വ്യാ നമ ഋൺത്രേ നമ ഓം ഓം ഋജുസ്വഭാവചിത്തുയാം ഋകാരമാവരുമ ഓം ഉജ്ജ്വലേജസേ നമ ഓം ഋക്ഷാദിഥാ നമ ഓം പുഷരാക്ഷായ നമ ഓം ലുപ്തന്യ നമ ഓം ശമ കാത്തിയ നമ ഘന ഓം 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 കാന്തിദായ ഘനായ കണക്കനക भूषाय नमः ॐ खद्योताय नमः ॐ लुणिताखखखिलदैत्याय नमः ॐ सत्यानन्दस्वरूपिणे नमः ओम् अपवर्गप्रदाय नमः ओमार्तशरण्याय नमः ओमेकाकिने नमः ओं भगवते नमः ॐ सृष्टिस्थ्यन्तकारणे नमः ओं गुणात्मने नमः ॐणीभृते नमः ॐ बृहते नमः ॐ ब्रह्मणे नमः ओमैश्वर्यदाय नमः ॐ सर्वाय नमः प्रकाशाय नमः ॐ नमः नमः ॐ ॐ भक्तवस्याय नमः ॐ ओजस्कराय नमः ॐ जैने नमः ॐ जगदानन्दहेतवे नमः ॐ जन्ममृत्युजराव्याधिवर्जिताय नमः ॐ ॐस्थान्समारूढस्थाय नमः ॐ असुरारये नमः ॐ कमनीयकराय नमः ॐ अब्जवल्लभाय नमः ॐ न्तर्व्रहीप्रकाशाय नमः ॐ अचि्याय नमः ॐ मात्मरूपि नम ओमच्युताय नम ओम अमरीषा नम ओम परस्म ज्योतिषे नम ओमस्कराय नम ओम रवये नम ओम हर नमत्मे नम ओम तरुणाय नम ओम वरेड्याय नम ओम ग्रहात नम ओम भस्क नम ओिमध्याताय नम ओम सौख्यप्रदाय नम ओम सकल सकलजगद नम ओम सूर्याय नम ओम कवय नम ॐ नारायणाय नमः ॐ परीशाय नमः ॐ तेजोरूपाय नमः ॐ हिरण्यगर्भाय नमः ॐ सम्पत्कराय नमः ॐ इष्ठार्ददाय नमः ॐ सुप्रसन्नाय नमः ॐ श्रीमते नमः ॐ श्रेयसे नमः ॐ सौख्यदायिने नमः ॐ दीप्तमूर्ताय नमः ॐ निखखखिलागमवेद्याय नमः ॐ सूर्याय नमः श्री आदित्यहृदयस्तोत्रा ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमप्यागतो रणम् उपगम्या प्रविद्राम मगस्त्यो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा जयिष्यसे पुण्यं पुण्यम् सर्वशत्रो विनाशनम् जयावहम् जपम् मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् रोष तेजस्वी रस्मि भावन एष देवासुरगणान् लोकान् पापी गभीस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः यमः ोमो आं पां पतिः पितरो वसवसाध्य अश्विरो मरुतो मनुः वायुर्वहनी प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यः खगः पूसागवस्तिशो भानुर्हिरण्यरेतादिवाकरः हरिदस्व सहस्रार्चिः सप्तसप्तरिमरीचिमान् तिमिरुर्मथन शम्भो स्पष्टा मार्तण्डकोऽभान् हिरण्यगर्भ स्करो रविः अग्निगर्भोदिते पुत्रः शङ्काशिशिरनाशन व्योमनाथस्तमो वेदीजुः सामपारगः घनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्यु पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणा मदिपो विश्वभावनः पि तेजस्वे द्वादशात्पन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानाम्पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ब्रह्मेशानाच्युतेशाय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौत्राय वपुषे नमः तमुग्नाय हिमग्नाय शत्रुघ्नाय मितात्मनि कृतनग्नाय देवाय ज्योतिषाम्पतये नमः तप्तजामीकराभाय हरये विश्वकर्मणि नमस्तमोऽभिनिग्नाय रुचये लोकसाक्षिणे नासत्येष वैभूतं त्वमेव सृजति प्रभुः पायत्ये स तपत्ते स वर्षत्येष गवस्तिभिः एष सुप्तेषु सु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् देवाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभु एनमापत्सु कृच्छेषु कान्तारीसुभयेषु च कीर्तयन्पुरुष कश्चिन्नावसीदति राघव पूज्यस्वेनमेकाग्रो देवदेवं जगतपतिम् एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगामसा यथागतम् एतच्छित्वा महातीजा नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्यपत्वेदं परं हर्षमवाप्तम् सुचिरभूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता व्रतस्तस्य वदेऽभवत् अथरविरवदनिरीक्ष्य रामम् मुदितुमनाः परमं प्रहिष्यमाणः निशि चरति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीशौर्यकवचं श्रृणस्वामुनि शार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदिप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रामेतदुदीरयेत् शिरोमे वास्करा पातु ललाटे मेमितद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः णं धर्मगृणिं पातु वदनं वेदवाहनः जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादश आत्मा सर्वागं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके यः करेत वसगाः सर्वसिद्धयः सुस्त्रातो यो जपे सम्यक् यो धीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखम् पुष्टिं च विन्दति ॐ अरुणाय नमः शरण्याय नमः ॐ करुणारससिन्धवे नमः ॐ ओमस्मान् बलाय नमः ॐ ओमार्दरक्षकाय नमः ॐ आदित्याय नमः ॐ आदिभूताय नमः ओम् अखिलागमवेदिने नमः ॐ अच्युताय नमः ॐ अखिलज्ञाय नमः ॐ अनन्ताय नमः ॐ ओमिनाय नमः ॐ विश्वरूपाय नमः ॐ ओमिज्ञाय नमः ओमिन्द्राय नमः

ഓഷി കെ നമ ഓം ഊർജസ്വല നമ വീരാ ഓം നിർജരാം ജയാ ഓം ഉരുദ്വയാരുപയുക്തസാരഥായവന്ദയാ ഓം ഋംഗം ഋഷചക്ചരാ ഓം ഋജുസ്വഭാവചിത്തുയാം ഋകാരമാവരുപാ നമ ഓം ഉജ്ജ്വല േ നമ ഓം ഋക്ഷാദിഥാ നമ ഓം പുഷരാക്ഷാ നമ ഓം ലുപ്തന്യ നമ ഓം ശന്യ നമ കാ ഓം ഘന ഓം കണക്കണകൂഷാ നമ ഓം ഖദ്യോതം ലൂണിതഖിലയ നമ ഓം സത്യാനന്ദസ്വരുപണേ നമ ഓം അപവർഗപ്രദ നമ ഓമാർത്തശ്യയ നമ ഓമേകാക ഭഗവത്തെ നമ ॐ सृष्टिस्थ्यन्तकारिणे नमः ॐ गुणात्मने नमः ॐ घृणीभृते नमः ॐ बृहते नमः ॐ ब्रह्मट्ट्ये नमः ॐ ॐश्वर्यदाय नमः ॐ सर्वाय नमः ॐ हरिदस्वाय नमः ॐ सौराय नमः ॐ दशदिक्सम्प्रकाशाय नमः ॐ भक्तवस्याय नमः ॐ ओजस्कराय नमः ॐ जैने नमः ॐ नमः ॐ जन्मृत्युजरा नमः स्थान सामूढ़स्थाय नमसुराय नम ओम कमनीयक नम ओम अब्जवल्लभाय नम ओम अंत्रहिप्रकाशा नम ओम अचिंत्याय नम नमः नम अच्युताय नम ओम अमरीशा नम ओम परस्मै ज्योतिषे नम ओमस्कराय नम नमः रमे नम नमः नमत्म नम ओम तरुणा नम ओम वरेड्याय नम नमः वंग्रहालाम् पदाय नमः ओम हंसकाय नमः ओमादि मध्यंतर रहिताय नमः ओम साख्यप्रदाय नमः ओम सकल जगताम् पदाय नमः ओम सूर्याय नमः ओम कवै नमः ओम नारायणाय नमः ओम पैशाय नमः ओम तेजुरूपाय नमः ओम हिरणलिगर्भाय नमः ओम संपत्कराय नमः ओम इष्टार्थदाय नमः ओम सुप्रसन्नाय नमः ओम श्रीमते नमः ओम श्रीयसे नमः ॐ सौखदायिने दीप्तमूर्ताय नमः ॐ निखिलागमवेद्याय नमः ॐ सूर्याय नमः श्रीयादित्यहृदय ततो युद्धपरिश्रान्तं समरे चिन्तया रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमव्यागतो रणम् उपगम्या प्रविद्राम मगस्त्यो भगवास्तदा राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन्वत्स जयिष्यसे आदित्यहृदयम् पुण्यम् पुण्यं विनाशनम् जयावहं जपं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं प्रणाशनम् चिन्ताशोक प्रशमन रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनीश्वरम् सर्वदेवात्मको रोष तेजस्वी व्रस्मिभावना एष देवा सुरगणान् लोकान् पाति गभीस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रोदनद कालो यमः सोमो आं पां पितरो वसवसाध्य अश्विनौ मरुतो मनुः वायुर्वहनी प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यः खगः पूसागवस्तिमान् गवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः हरिदस्व सहस्रार्चिः सप्त सप्तचिमान् तिमिरोन्मथ न शम्भो स्पष्टामार्तण्डकोऽसुभान् हिरण्यगर्भः शिशिरस्तपनो रविः अग्निगर्भोदिते पुत्रः शङ्काशिशिरनाशन व्योमनाथस्तमो वेदी ऋगियजुः सामपारगः घनवृष्टेरपामृत्रो विन्ध्यवीथिप्लवङ्गमः आतपीमण्डली मृत्यु पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणा मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नम् नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानाम्पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो हा। नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते सूराय सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमुग्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नग्नाय देवाय ज्योतिषाम्बतये नमः सप्तजामीकराभाय हरये विश्वकर्मणि नमस्तमोऽभिनिग्नाय रुचये लोकसाक्षिणे नासक्ते स वैभूतं त्वमेव सृजति प्रभुः पायत्ये स तपत्ये स वर्षत्ये स गवस्तिभिः एष सुप्तेषु सु जागर्ति भूतेषु सु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभु एनमापत्सु कृच्छेषु कान्तारीसुभयेषु च कीर्तयन् पुरुष कश्चिन्नावसीत् राघव पूज्यस्वेनमेकाग्रो देवदेवं जगतपतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगामसा यथागतम् एतच्छुत्वा महातेजा भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यम् प्रेक्ष्यपत्वेदम् परं हर्षमवाप् सुचिरभूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतम् सर्वयत्नेन महता व्रतस्तस्य वदेभवत् अथरविरवदनिरीक्ष्य रामम् मुदितमनाः परमं प्रहिष्यमाणः निशि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीसूर्यकवचम् श्रृणुस्वामुनिशार्दूल सूर्यस्य कवचम् शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदिप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रामेतदुदीरयेत् शिरोमे वास्करा पातु ललाटे मे तद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगृणिं पातु वदनं वेदवाहनः जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दौ प्रभाकरं पातु वक्षः पातो, पातो जनप्रियः पातु पादौ द्वादश आत्मा सर्वागं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रम् लिखित्वा भूर्जपत्रके यः करे तस्य वसगाः सर्वसिद्धयः सुश्रातो यो जपे सम्यक् यो धीते स्वस्थमानसः स्वरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति ॐ अरुणाय नमः ॐ शरण्याय नमः ॐ करुणारससिन्धवे नमः ॐ ओमस्मान् बलाय नमः ॐ ओमार्दरक्षकाय नमः ॐ ओम आदित्याय नमः ॐ आदिभूताय नमः ॐ ओमखिलागम् वेदिने नमः वम अच्युताय नमः वमखिलज्ञाय नमः वमन्ताय नमः वमिनाय नमः ॐ विश्वरूपाय नमः ॐ विज्ञाय नमः ॐ इन्द्राय नमः ानवे नमः मिन्दिरामन्दिराप्ताय नमः वो नमः ॐ सुप्रसन्नाय नमः ॐ सुशीलाय नमःवर्चसे नमः ॐ वसुप्रदाय नमः ॐ वसवे नमः ॐ वासुदेवाय नमः ॐ उज्ज्वलाय नमः ॐ उग्ररूपाय नमः ॐ ॐगाय नमः ॐ विवस्वते नमः ॐ ओमुद्यतकिरणजालाय नमः ॐ ऋषिकेशाय नमः ॐ ॐजस्वलाय नमः ॐ वीराय नमः ॐ निर्जराय नमः ॐ जयाय नमः ॐ उरुद्वयाभावरूपयुक्तसारथय नमः ഋഷി വ്യാ നമ ഓം ഋൺത്രേ നമ ഓം ഋക്ഷചരാം ഋജുസ്വഭാവചിത്തുയാം ഋകാരമാവരുമ ഓം ഉജലേജസേ നമ ഓം ഋക്ഷാദിഥാ നമ ഓം പുഷരാക്ഷായ നമ ഓം ലുപ്തന്യ നമ ശം കാ ഓം ഘന നമ ഓം കണക്കണകൂഷ നമ ผมขัดดียตายนะมหาม ം ലൂണിതൈത്യാ നമ സത്യാനന്ദസ്വരുപണേ നമ ഓം അപവർഗപദായ നമ ഓമാർദശ്യയ നമ ഓമേകാക ഭഗവത്തെ നമ ഓം സൃഷ്ടിസ്ഥ്യന്തേ നമ ഓം ഗുണാത്മന ഓം ഘൃണിവൃത്തെ നമ ഓം ബൃഹത്തെ നമ ഓം ബ്രഹ്മേ നമ ഓമൈദായ നമ ഓം സർവായ നമ ഓം ഹരിദസ്വായ നമ ഓം സൗരായ നമ ഓം ദിവസ श्रुदिक्सम्प्रकाशाय नमः ॐ भक्तवस्याय नमः ॐ ओजस्कराय नमः ॐ जैने नमः ॐ जगदानन्दहेतवे नमः ॐ जन्मृत्युजरा व्याधिवर्जिताय नमः वमुच्चस्थान् समारूढस्थाय नमः त्वमसुरारय नमः ॐ कमनीयकराय नमः त्वम अब्जवल्लभाय नमः त्वमन्तर्व्रहीप्रकाशाय नमः ॐ अचिन्त्याय नमः ओम आत्मर उपृणि नमः ओम अच्युताय नमः ओम मरीशाय नमः ओम परस्मै ज्योतिषे नमः ओम महस्कराय नमः ओम रवये नमः ओम हरये नमः आत्मने नमः ओम तरुणाय नमः ओम वरेड्याय नमः ओम ग्रहालंपतये नमः ओम हंसकाय नमः उमादि मध्यंतर रहिताय नमः ओम साख्यप्रदाय नमः ओम सकल जगताम्पतये नमः ओम सूर्याय नमः ओम कवै नमः ॐ नारायणाय नमः ॐ परीशाय नमः ॐ तेजोरूपाय नमः ॐ हिरण्यगर्भाय नमः ॐ सम्पत्कराय नमः ॐ इष्ठार्ददाय नमः ॐ सुप्रसन्नाय नमः ॐ श्रमते नमः ॐ श्रेयसे नमः ॐ सौखदायिने नमः ॐ दीप्तमूर्ताय नमः ॐ निखखखिलागमवेद्याय नमः ॐ सूर्याय नमः